मूकपञ्चशती मन्दस्मितशतकम् 41-50 मानघ्रन्थिविधुन्तु देनरभसात् आस्वाद्यमानी नवं प्रेमाडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां मुहुरिमाम् उन्मीलनं जग्मुषीं चेतशीलयते चकोरचरितं चन्द्रार्तचूडामणेः कामाक्षी स्मितमञ्जरीं तव भजे यस्यात्मिषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्धामया शुण्डया सूनुस्तेऽपि सशङ्कया शुकुहना दन्तावलग्रामणी गाढाक्लेशविमर्दसम्भ्रमवशादुद्दाममुक्ता गुणं प्रालम्बे कुचकुम्भयोर्विगलिते दक्षत्मिषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे खेलतु कामकोटिहृदये सान्त्रस्मितांशुच्छडां मन्दारे तव मन्तरस्मितरुचाम् आत्सर्यमालोक्यते कामाक्षी स्मरशासने च नियतः रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृशयते शुद्धानां कथमीतृषि गिरिसुते अशुद्धातशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिघटैः मन्दागिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षी स्मितमञ्जरी तव वचः वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरी मन्यादृशीं चन्द्रिकाम् एकां रेशकुटुम्बिनी प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुर्हेण ते रचयतः काचिद्दशां कौड्मलीम् आस्यां भूरुगमम्बकीं च शनकैः आलम्बते फुल्लताम् आस्तीर्णाधरकान्तिपल्लवचये पातं मुहुर्जग्मुषीं मारद्रोगिणि कन्दलस्मरशरं ज्वालाबलिं व्यञ्जति निन्दन्ति घनसारहारवलय ज्योत्स्नामृणालानि ते कामाक्षि स्मितचातुरी विरगिणीं रीतिं जगाहेतराम् सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोगं नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाड्यानृणां श्रीकामाक्षि तव स्मितद्युतिमयी
चित्रीयते चन्द्रिका कुण्ठीकुर्युरमी कुबोधघटना मस्मन्मनोमातिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्राग्मणि कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुताडम्बरम् प्रेङ्कन्तः शरदम्बुदायिव शनैः प्रेमालिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमां सिन्धौ मुहुर्मन्थरम् श्रीकामाक्षि तव स्मितां शुनिकराः श्यामायमानश्रियः नीलाम्बोधर नैपुणीं तत इतः निर्निद्रयन्त्यञ्जसा।